नमो नमः। अहमस्मि भवतां संस्कृत शिक्षकः आशीषः। अपूर्वायाः पाठशालायां स्वागतं भवतां सर्वेषां। यथा वयं सर्वे अपि संस्कृतं पठनं सर्वे संस्कृतं पठनस्य या पठन्तः स्मः। वयं सरल संस्कृतं पठितुम् इच्छामः। तर्हि अत्र किञ्चित् किञ्चित् वा भाषणं श्रवणीयं श्रोतव्यं, तदा एव किञ्चित् किञ्चित् संस्कृतं आगच्छति। अद्यतनविषयः पक्षीणां नामानि। संस्कृतभाषायां पक्षीणां कृते किं किं वदामः वयम् अत्र पश्यामः। तर्हि कुतो विलम्बः, आरम्भं करोमि। मयूरः, ठीक है, मयूरः, उल्लूकः, इन प्लेस उल्लूकः आल्सो विल गेल वी कैन से वयम वदामः उल्लूकः, चटका, और चटकः भी होता है चटका, कपोतः, किम कपोतः, काकः, शेनः, ठीक है, तस्य अपरः नाम गरुडः अपि अस्ति, पिक्चर मध्ये अस्ति, कुक्कुटः, कुक्कुटः, ओके, कुक्कुटः, मरालः, और वी कैन से हंसः, जैसे यहाँ हिंदी में लिखा हुआ है हंस, तथैव मरालः और हंसः, शुकः, ठीक है, शुकः, गृद्धः, वकः, वर्तकः, जतुका, किम जतुका, सारसः, ठीक है, सारसः, आताई, मीनरंगः, महोघः, अगेन डव, कपोतः, अगेन मयूरः, शुकः, सुरप्रिया, अगेन तद ईगल, गरुडः इज रिपीटेड, चटकः, धन्यवादः। तो एतस्य पठनस्य आवश्यकता का अस्ति इति यदि वयं